बृहते च बर्खेसे वृद्धाय च प्रते च नमो ज्ञाय च प्रथमाय च नमः आशवे चाजिराय च नमः शेख्याय च शेभ्याय च नमः ऊर्म्याय च पुष्पण्याय च नमो द्विव्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्वाय च नमो जगण्याय च पुण्याय च नमः सोभ्याय च नमो जाम्याय क्षेम्याय च नमः श्लोक्याय च वसान्याय च नमः उर्वर्याय च कल्याय च नमो कक्षाय च नमः प्रज्वलाय च नमः शुकेनाय च शुरधाय च नमः शूराय च भवेदिने च नमो बिल्मिने च कवचिने च नमो भर्मिने च वर्धिने च नमः सेनाय च नमो डुण्डुभ्याय च अनन्याय च नमो कृष्णवे च पुरुषाय च नमो निहंगिने च खुदिमते नमः तीक्ष्णे खवे च युधिने च नमः स्वायुधाय च सुधन्वने च नमः तृतीयाय च वत्याय च नमः काट्याय च नीप्याय च नमः कुल्याय च सर्व्याय च नमो नादेयाय च वैशन्ताय च नमः कोप्याय च वट्याय च नमो विद्याय च तप्याय च नमो वेग्याय च विदुत्याय च नमो वर्ख्याय च नमो भात्याय च रेख्याय च नमः वातव्याय च वातुपाय च नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शङ्कवे च वजुवदाय च नमः उग्राय च भीमाय च नमो ग्रेवदाय च नूरेवदाय च नमो हन्त्रेतहनियते च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयङ्कराय च नमः शिवधराय च नमः भार्याय च भार्याय च नमः प्रतरणाय च उतरणाय च नमः सेध्याय च कुल्याय च नमः शक्व्याय च भेण्याय च नमः निगत्याय च प्रभाह्याय च नमः किकौशलाय च शयनाय च नमः कपतिने च मृदुकेशाय च नमः